श्री निर्गुण पादुका दर्शन शांत हो श्री गुरु दत्ता मम चित्ता शमवी शांत हो श्री गुरुदत्ता मम चिता क्षमवियाता श्री श्री गुरु सर्वथा तू तो ही तकरता तू आपत स्वजनम धाता सर्वथा तू तो सीता ता भय करता तू भय हता दंड बंडधरिता तू परिपाता तुजु बात मिना दुधी वार्ता तू आता आश्रयदाता शांत हो गुरुनाथा जरिदण्डा जरिषि यथा सरियामि गाणि गाथा तव चरणे नम उ माता तु तथापि दण्डिषिदेवा उणातामगगरुधा वा सोडविता तु सदा

चण्डिता हि आमी पापि पुनरपि सुखतथापि आवरि न च सन्तापि गच्छता स्खलनं क्वापि अस्य मानुनि न च हो कोऽपि निजकृपाले

पाऊल पडत सांभाळून मार्गावरता आणता न ता निज बिरुदा आणुणी चित्ता तू पतीत पावन वळे आता आम्हावरता करुणा घन तू गुरुनाथा परिवार, दासामी हे नवपदी अरपु असार संसाराहित आभार परिहरिषि करुणा सिंधो, ऋषि करुणा तू तूनानाथ सुबंधो आम्हा अखलेशन बाधो वासुदेव प्रार्थित दत्ता श्रीपादश्रीवल्लभ त्वम् सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्य क्लेशहारिन्सुकीर्ते घोराकष्टाद्दुद्धरास्मान्नमस्ते नमस्ते त्वन्नो माता त्वम् पिताप्तोऽधिपस्त्वम् त्राता सद्गुरुस्त्वम् त्वाम् सर्वस्व प्रभो विश्वमूर्ते घोराकष्टा उद्धरास्मान् नमस्ते पापम् तापम् व्याधिमाधिम् च दैन्यम् भीतिम् क्लेशम् त्वम् ्रातारन्नो वीषयीशास्तजूर्ते घोराकष्टा दुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वम् शरण्योऽकहर्ता कुर्वा त्रेयानुग्रहम् पूर्णराते घोरात् नमस्ते धर्मे प्रीतिम् सन्मतिम् देवभक्तिम् सत्सङ्गाप्तिम् देहि भुक्तिम् च मुक्तिम् भावासक्तिम् चाखिलानन्दमूर्ते घोरात् नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठेन्नियतो भक्त्या स श्रीधत्तप्रियो भवेत्